अकुहविसर्जनीयानां कण्ठः, इचुयशानां तालुः, रटु रषाणां मूर्धा, लतु लसानां दन्तः, उपूपद्मानीयानाम् ओष्ठौ, न्यमङणनानां नासिका च, एदैतोः कण्ठतालुः, ओदौतोः कण्ठोष्ठं, वकारस्य दन्तोष्ठं, जिह्वामूलीयस्य जिह्वामूलम्, अनुस्वारस्य नासिका। अकुहविसर्जनीयानां कण्ठः, इचुयशानां तालुः, रटुरषाणां मूर्धा, लतुलसानां दन्तः, उपूपद्मानीयानाम् ओष्ठौ, न्यमङणनानां नासिका च, एदैतोः कण्ठतालुः, ओदौतोः कण्ठोष्ठं, वकारस्य दन्तोष्ठं, जिह्वामूलीयस्य जिह्वामूलम्, अनुस्वारस्य नासिका।